पत्रं कर्णेऽपि शृणुयाम देवाः पत्रं पक्षे माक्षुभिर्यचन्त्राः स्थिरैरङ्गैर्ढोट्टुवागुं सत्तनूपिगि यसेम देवहितं यतायुः स्वस्ति न इन्द्रो भद्रस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षयो हरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। अथ गणपति अथर्वशीर्षं व्याख्यास्यामः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दर्तासि त्वमेव केवलम् अर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं वाम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुत्थानमवशिष्यम् अवपश्चादात् अवपुरस्तादात् अवोद्धरादात् अवदक्षिणादात् अवसोर्धावधात् अवाधराधात् सर्वतो मां पाहि भागि समन्तात् त्वं वाङ्मयत्वं चिन्मयः त्वं मानान्तमयत्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं तस्तत्तिष्ठति सर्वं जगदिदं त्वयलयमेष्यति सर्वं जगदिदं त्वय प्रत्येरि त्वं भूमिरापो नलो नीलो नभः तं सत्पारिवाक्पथानि त्वं गुणत्रयायतीरः त्वं देहत्रयायतीरः त्वं कालत्रयायतीरः त्वं मूलाधारस्थितो असि नित्यं त्वं शक्तित्रयात्मः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुत्वं रुद्रत्वं इन्द्रत्वं वायुत्वं सूर्यत्वं चन्द्रमात्वं ब्रह्मभूर्भुवस्वरं घनाधिं पूर्वमचार्यवर्णाधिं तदनन्तरम् अनुस्वारभरधरः अर्धेन्दुलसितं तारेण रुद्रम् एतत्त्वमनुस्वरूपं गहरो भूर्वरूपम् अहारो मध्यमरूपम् अनुस्वारसान्तयरूपं बिन्दुरुद्ररूपं नादसन्धानुं सगुंहिता शन्तिः शैषा गणेशविद्या घनगरुषिः नित्युद्गायत्री सन्तः गणपतिर्देवता ॐ खं खं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि धन्नो तन्ति प्रचोदयात् एकदन्तं चतुरस्तं पाशामङ्कुशधारिणं रथं च वरदं हस्ते पिप्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाचसं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैषजभूषितं भक्तानुगम्बिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्याधो बृहदे पुरुषात् परम् एवं ध्याययति यो नित्यं स योगिनां वरः नमो भ्रातपतये नमो गणपतये नमो प्रमथपतये नमो हस्तुलम्पोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतत् सर्वशीषं योतित स ब्रह्मभूयाय कल्पते स निर्विघ्नैर्न बाध्यते स सर्वत्र सुगमेतते
स पञ्चमहापापात् प्रमुच्यते सायं मधियानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातःप्रयज्ञानो भावो अभावोपवति सर्वत्र धीयानो भवैक्नोपवति धर्मार्थकाममोक्षं च विन्दति इद अधर्मशीर्षं मशिष्याय न देयं ययति मोकात्तास्यति स पापियान् भवति सहस्र आवर्णात्यं यं काममदीरतं तामनेन सातयेत् अनेन कनपितमविषञ्जरिवाग्मी भवति सदुत्यामनसञ्जपति सः विद्यावान् भवति इतत्कर्मण भाग्यं ब्रह्मात्म्याभरणं विद्या न पिबेति कथा सनेदि यो दुर्वाङ्कुरर्यजति स वैश्रवणो भवो भवति यो लाजैर्यसति स यशोवान् भवति स मेधावान् भवति यो मोदकः सहस्रेण अजति स वाञ्छितबलवमाप्नोति य साञ्जय समित्पिर्जयति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ग्रहायित्वा सूर्यवर्चस्सी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्दरो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यभायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति एवं वेद उपनिषद् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं गर्वावहै तेजस्विनावधीरमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ पत्रं घर्नेऽपि शृणुयाम देवाः पत्रं पक्षे माच्छुभ्र्यचन्द्राः स्थिरैरङ्गैरुट्टवागुं सस्तनूभिः यसेव देवहितं यतायुः स्वस्ति न इन्द्रो वृद्रस्रवा स्वस्ति न भूषा विश्ववेदाः स्वस्ति न दाक्षयो हरिश्चनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः ॐ श्रीमहागणपतये नमः।